नमस्कारः। संस्कृतशिक्षणे सूचनासम्प्रेषणप्रविधिः फ्लिप्ड अधिगमश्च। अहं विद्यावारिधिः नीलाभतिवारी राष्ट्रीयसंस्कृतसंस्थानस्य मानितविश्वविद्यालयस्य श्रीसदाशिवपरिसरे जगन्नाथपुर्याम् उडिसायां शिक्षाशास्त्रविभागे सहायक आचार्यत्वेन कार्यरतः अस्मि। संस्कृतशिक्षणप्रविधिविषये श्री लाल बहादुर शास्त्री राष्ट्रीयसंस्कृतविद्यापीठस्य पक्षतः आयोजिते ऑनलाइन पुनश्चर्या पाठ्यक्रमे भवतां हार्दिकं स्वागतम्। अस्य अन्वितेः अध्ययनानन्तरम् अध्येतारः सूचनासम्प्रेषणप्रविधेः स्वरूपेण परिचिताः भविष्यन्ति। अध्येतारः संस्कृतशिक्षणे सूचनासम्प्रेषणप्रविधेः अनुप्रयोगम् अधिगमिष्यन्ति। अध्येतारः फ्लिप्ड अधिगमस्य सम्प्रत्ययं ज्ञास्यन्ति। स्वकक्षायां फ्लिप्ड अधिगमस्य वातावरणनिर्माणे समर्थाः भविष्यन्ति। वयं पठितवन्तः यत् अनादिनिधनानित्याः वागुत्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वाः प्रवृत्तयः। महाभारतस्य श्लोकोऽयं यत् लोके प्राचीनतमा भाषा भवति संस्कृतं। संस्कृतवाणी सृष्टिकर्तुः ब्रह्मणः मुखात् निःसृता इति भारतीयं मतम्। ऐतिहासिक आधारेण अपि भारोपीयपरिवारस्य मुख्या भाषा संस्कृतमेव अस्ति। वस्तुतः संस्कृतस्य अयं कालः परिवर्तनकालः। अस्माकं कार्यपद्धतिः परिवर्तनकालः। कालेऽस्मिन् सर्वत्र सूचनासम्प्रेषणप्रविधेः प्राधान्यं दरीदृश्यते। शिक्षायामपि सूचनासम्प्रेषणप्रविधिम् आश्रित्य नित्यं नवाचाराः जायन्ते। आदौ चर्चयामः सूचनासम्प्रेषणप्रविधिविषये। अस्मिन् सम्प्रत्यये भागद्वयं वर्तेते। प्रथमः भवति सूचनाप्रविधिः, द्वितीयः भवति सम्प्रेषणप्रविधिः। प्राथम्येन सूचनाप्रविधौ विचारयामः। सूचनानां किम्? यदि ICT इन्फर्मेशन कम्युनिकेशन टेक्नोलॉजी इत्यत्र I इत्यस्य अभिप्रायः भवति इन्फर्मेशन सूचना। अत्र प्रश्नः उपस्थितः कीदृशी सूचना? तर्हि सूचनानां तादृशदत्तांशः यः कस्मिन्नपि स्वरूपे उत्पादितः भवेत्, ग्राहकेभ्यः अर्थपूर्णः भवेत्, वर्तमाने भविष्ये च यस्य उपयोगिता भवेत्। यथा प्राथमिकदत्तांशाः पुनश्च दत्तांशानां प्रसंस्करणं सूचना इति भवितुम् अर्हति। परिभाषां पश्यामः चेत् यूनेस्को संस्थानुसारेण सूचनाप्रविधिः तद् उपकरणं वर्तते येन सूचनायाः संग्रहणं, विखण्डनं, प्रक्रमणं, प्रकीर्णं च क्रियते। सूचनाप्रविधेः प्रमुखानि तत्त्वानि सन्ति संगणकस्य संग्रहणक्षमता, प्रक्रमणं, दूरसञ्चारप्रविधिः, सूचनायाः हस्तान्तरणं, सूचनायाः सम्पादनं, सूचनायाः संग्रहणं च। सूचनाप्रविधेः चरणाः के? तत्र आदौ सूचनायाः प्रक्रमणं, सूचनायाः संग्रहणं, सूचनायाः विखण्डनं, सूचनायाः प्रकीर्णनं, सूचनायाः गतिशीलता, सूचनायाः नियन्त्रणम्। इदानीं चिन्तयामः सम्प्रेषणप्रविधिः। सम्प्रेषणं नाम किम् इति प्रश्ने सति ICT इत्यत्र C वर्तते। C इत्यस्य अभिप्रायः कम्युनिकेशन, सम्प्रेषणम् इति। केन माध्यमेन सम्प्रेषणं, कस्य सम्प्रेषणम् इत्यादयः प्रश्नाः अत्र उपस्थिताः भवन्ति। तर्हि संगणकतन्त्रादि अंकीयमाध्यमेन सूचनायाः सम्प्रेषणं भवति। सम्प्रेषणप्रक्रियायां
प्रेषकस्य ग्राहकस्य च मध्ये नैकानि उपकरणानि प्रयुज्यन्ते। अस्याः प्रक्रियायाः आधारभूततत्त्वानि सन्ति प्रेषकः, माध्यमं, ग्राहकश्च। यः सूचनां प्रेषयति सः प्रेषकः। पुनश्च येन माध्यमेन प्रेषयति, यथा मौखिकसूचना भवितुमर्हति, लिखितसूचना भवितुमर्हति, सङ्गणकमाध्यमेन, ईमेल् माध्यमेन, ध्वनिविस्तारकमाध्यमेन इत्यादि माध्यमैः सूचनानां प्रसारणं भवितुम् अर्हति। अतः तन्नाम माध्यमं। पुनश्च यः सूचनां प्राप्नोति सः ग्राहकः इति। सम्प्रेषणप्रणाल्याः वर्गीकरणं कुर्मश्चेत् रेडियो तरङ्गसम्प्रेषणं, रेडियो वेव् कम्युनिकेशन् इति, सूक्ष्मतरङ्गसम्प्रेषणं, माइक्रोवेव् कम्युनिकेशन् इति, उपग्रहसम्प्रेषणं, सैटेलाइट कम्युनिकेशन् इति, तारसम्प्रेषणं, केबल कम्युनिकेशन् इति, तन्तुप्रकाशीय संप्रेषणं, फाइबर ऑप्टिक कम्युनिकेशन् इति। संस्कृतशिक्षणे सूचना संप्रेषण प्रविधेः प्रयोगविषये सम्प्रति चिन्तयामः। शैक्षिक अवसराणां प्रसाराय सूचना संप्रेषण प्रविधिः औपचारिक अनौपचारिकश्च शिक्षायै भवति। अयं प्रविधिः तादृश उपकरणानां समूहः स्रोतश्च वर्तते येषां प्रयोगः सूचना संप्रेषणे, सर्जने, प्रसारे, संरक्षणे, प्रबन्धने च क्रियते। संस्कृतशिक्षणे सूचना संप्रेषण प्रविधि विषये यदा चिन्तयामः चेत् पश्यामः यत् साम्प्रतिके युगे सर्वत्र हि प्रविधेः व्यापकता दरीदृश्यते इह लोके। न हि कश्चन जनः भवितुं शक्यते यः प्रविधेः प्रभावात् वञ्चितः स्यात्। नास्ति अत्र कश्चन सन्देहः यत् सकलक्षेत्रेषु प्रविधिः समाविष्टः विद्यते। संस्कृतशिक्षकाः प्रविधिप्रयोगकुशलाः स्युः। संस्कृतकक्षा नीरसा न स्यात्, अपि तु छात्राः सक्रियाः स्युः, कृत्वा अधिगच्छेयुः। एतदर्थं प्रविधिप्रयोगमाधृत्य शिक्षणे जातनवाचारेषु अन्यतमः नवाचारः वर्तते फ्लिप्ड अधिगम प्रणाली इति। फ्लिप्ड अधिगम नाम तो साम्प्रतिके काले ज्ञानस्य बहूनि संसाधनानि लभन्ते। अधुना कापि सूचना अङ्गुलीस्पर्शमात्रेणैव समक्षे आगच्छति। अतः छात्राः अपि इच्छन्ति यत् अध्यापकः केवलं पारम्परिकरीत्या न पाठयेत्, अपि तु शिक्षणे नूतनपरिवर्तनानि कुर्यात्। अतः शिक्षकैः छात्राणाम् अधिगमाय नूतनाः उपागमाः प्रयुज्यन्ते। तेषु उपागमेषु एकः भवति फ्लिप्ड अधिगम उपागमः। फ्लिप्ड अधिगमः वस्तुतः ब्लेंडेड अधिगमस्य एव कश्चन प्रकारः। फ्लिप इत्युक्ते विपर्ययः। यदा हिंदी भाषायाम् उच्यते उल्टा, उल्टी वा, तर्हि विपर्ययः अर्थात् पारंपरिक कक्षा अधिगम प्रणालेः विपर्ययः भवति फ्लिप्ड अधिगम इत्याख्ये उपागमे। विस्तृत अवबोधाय वयं WWH इत्याधारेण पश्यामः। WWH इत्युक्ते W प्रथमं वाट्, किम् अस्ति। गृहकार्यस्य स्थाने कक्षाकार्यं, कक्षाकार्यस्य स्थाने गृहकार्यं। यथा प्रायः कक्षायां विषयस्य प्रस्तुतीकरणं क्रियते, अतः वाचनस्य पठनस्य च प्राधान्यं भवति प्रायः संस्कृतकक्षासु। अत्र छात्रः विषयं गृहे एव पठेत्। फ्लिप्ड अधिगमे छात्रः विषयं गृहे एव पठेत्, अनन्तरं कक्षां प्रति आगच्छेत्। अपि च गहन अध्ययनाय ये गतिविधयः गृहे भवन्ति स्म, ते गतिविधयः कक्षायां भवेयुः इति फ्लिप्ड वाट्। अपरञ्च वाय्, किमर्थं फ्लिप्ड अधिगमः इति प्रश्नश्चेत् कक्षासमये समस्या निवारणाय प्रश्नकरणाय च अधिकः समयः आवश्यकः भवति। फ्लिप्ड अधिगमे एषः समयः प्राप्यते। प्रश्नकरणाय अवसरः मिलति, गहन अध्ययनाय अन्वेषणाय च अधिकं बलं दातुं शक्यते। तृतीयं वर्तते हाउ, कथम्।
किम् अस्ति फ्लिप्ड इति वयं दृष्टवन्तः, किमर्थम् अस्ति फ्लिप्ड अधिगमः इत्यपि दृष्टवन्तः। इदानीं चिन्तयामः कथं भवेत् फ्लिप्ड इति। तर्हि सामान्यं ऑनलाइन ऑफलाइन सूचना संप्रेषण प्रविधेः प्रयोगमाध्यमेन छात्राः शिक्षकाश्च कार्यमिदं सम्पादयितुं शक्नुवन्ति। फ्लिप्ड अधिगमस्य प्रमुखाः आधाराः चत्वारः भवन्ति। चत्वारः स्तम्भाः इत्यपि वयं कथितुं शक्नुमः। प्रथमं नम्यं वातावरणम्। अयम् आधारस्तम्भः अधिगमाय नम्यवातावरणं कल्पयति। अस्य आधारस्तम्भस्य वैशिष्ट्यं बिन्दुरूपेण वयं पश्यामः। प्रथमम्, अस्मिन् विविध अधिगमप्रणाल्यः भवन्ति। अपरञ्च शिक्षकः पाठ आधारितस्य अन्वित्याधारितस्य वा विषयवस्तुनः संयोजनं कर्तुं शक्नोति। छात्राः वैयक्तिकरूपेण समूहे च अध्ययनं कर्तुं शक्नुवन्ति। मूल्याङ्कने अपि नम्यता कल्पनीया वर्तते फ्लिप्ड अधिगम प्रणाल्यां। द्वितीयः आधारः भवति अस्याः प्रणाल्याः यत् अधिगम संस्कृतिः। अयं द्वितीयस्तम्भः छात्राणां सहभागित्वं कल्पयति, छात्र केन्द्रित अधिगमं सुनिश्चयति। अस्य वैशिष्ट्यं पश्यामश्चेत् फ्लिप्ड अधिगमस्य संस्कृति अध्यापक केन्द्रिता न अपितु छात्र केन्द्रिता भवति। अत्र छात्रस्य प्राधान्यं भवति। अपरञ्च व्याख्यानस्थाने नूतन विषयाणाम् अन्वेषणाय अवसरः भवति। अधिगम अवसराणां निर्माणम्। अपरञ्च ज्ञानस्य संरचनायां छात्राणां सक्रिय सहभागित्वं। स्वाधिगमस्य स्वमूल्याङ्कनम् अपरा विशेषता। विषयाणां गहन अध्यापनम्। अनेन माध्यमेन यदा शिक्षणं भवति तदा स्वतः एव विषयाणां गहन अध्यापनं गहन अध्ययनं च जायते। तृतीयः आधारः फ्लिप्ड इत्यस्य भवति साशय विषयवस्तु। आधारस्तम्भेऽस्मिन् छात्राणाम् अधिगमाय सुविचारित अधिगमसामग्र्याः प्रयोगकल्पनं विद्यते। अस्य प्रमुखाः विशेषताः सन्ति। प्रथमा, कक्षा समयस्य सदुपयोगाय सुविचारित विषयवस्तुनः प्रयोगः। अपरञ्च विभिन्नानां सक्रिय अधिगम रणनीतीनां प्रयोगः। रणनीतीनाम् आव्यूहानां व्यूहरचनानां वा सक्रिय प्रयोगः अत्र जायते। तथा स्ट्रेटेजी व्यूहरचना शिक्षकेण कक्षायां क्रियते प्रायः संस्कृत अध्यापन समये, यत् तेन माध्यमेन छात्राणां सक्रियता अधिका स्यात्, छात्राणां कृते अधिकः अवसरः स्यात्। अपरं विषयानुगुणं स्तरानुगुणं च विधिप्रविधीनां प्रयोगः। छात्राणां यथा स्तरः, छात्राणां यथा विषयः, तदनुगुणं विधेः प्रयोगः प्रविधेः प्रयोगः च करणीयः भवति। चतुर्थः प्रमुखः स्तम्भः भवति दक्षः व्यावसायिकः शिक्षकः। व्यावसायिकः नाम तत्र स्वस्य वृत्तौ सः दक्षः स्यात् इति। दक्षशिक्षकः कीदृशः भवति? शिक्षायां शिक्षकस्य महत्त्वं तु सर्वविदितमेव। विषयदक्षतया साकं विषयसङ्क्रान्तिरपि महात्म्यं भजते। यथा कालिदासेन उक्तं, श्लिष्टा क्रिया कस्यचित् आत्मसंस्था और संक्रांतिरन्यस्य विशेषयुक्ता और यस्योभयं साधु सशिक्षकाणां धुरी प्रतिष्ठापयितव्य एव। अर्थात यह शिक्षकः केवलं स्वयं विषयं जानाति, विषयस्य विशेषज्ञः भवति, किन्तु तस्य संप्रेषणं कर्तुं समर्थः न भवति। तादृशः अपि शिक्षकः भवति, किन्तु सः श्रेष्ठः न। केचन शिक्षकाः भवन्ति संक्रमणम् अत्युत्तमरीत्या कुर्वन्ति, किन्तु विषयज्ञानं तेषां पार्श्वे न भवति, सः शिक्षकः अपि उत्तमः न। अत्र फ्लिप्ड अधिगमनिमित्तम् एतादृशः शिक्षकः स्यात् यस्मिन्
संप्रेषण कौशलमपि स्यात्, विषयस्य पर्याप्तं ज्ञानमपि स्यात्। यदि तादृशः शिक्षकः अस्ति चेदेव सः फ्लिप्ड अधिगमप्रणाल्याः सम्यक् प्रयोगं कृत्वा संस्कृतकक्षां सञ्चालयितुं शक्नोति। अनया सूक्तया शिक्षकस्य महत्त्वं संस्कृतवाङ्मये वर्णितं वयं जानीमः। अतः शिक्षकस्य दक्षता अधिगमाय अत्यावश्यकी। फ्लिप्ड कक्षाधिगमे अपि शिक्षकस्य दक्षतायै बलं दीयते। कथम्? अयं शिक्षकः कक्षासमये छात्राणां निरन्तरं निरीक्षणं करोति, छात्रेभ्यः सततं प्रतिपुष्टिं ददाति। एवं नास्ति यत् छात्राः सक्रियाः भवन्ति तर्हि शिक्षकस्य कार्यं निष्क्रियः जातः, शिक्षकः निष्क्रियः भवेत्, शिक्षकस्य कार्यं न्यूनं जातं, तथा नास्ति। यदि छात्राः सक्रियाः सन्ति, छात्रेभ्यः कार्यं दत्तं, तर्हि शिक्षकस्य कार्यं छात्राः यत् कुर्वन्ति तस्य निरीक्षणम् अपि च सततं प्रतिपुष्टिप्रदानं, छात्राणां कार्यस्य मूल्याङ्कनमपि, प्रतिपुष्टिप्रदानेन सह मूल्याङ्कनमपि सहैव करोति। संरचनात्मकं मूल्याङ्कनम् अत्र शिक्षकः करोति। स्वनिर्देशने परिष्काराय छात्रैः सह अन्तःक्रियामपि करोति। एवम् आवश्यकं नास्ति यत् शिक्षकेण यदुक्तं, यद् निर्देशनं दत्तं तद् अन्तिमं। यथा यथा निर्देशनानुकूलं छात्राणां क्रिया भवति और यदि क्रिया माध्यमेन उद्देश्यस्य पूर्तिर्न जायते चेत् छात्रैः सह चर्चां कृत्वा शिक्षकः स्वनिर्देशने अपि परिष्कारं कर्तुं शक्नोति। और छात्राणां कृते शिक्षकः सर्वत्र सर्वदा उपलब्धः भवति, कक्षायामपि कक्षातः बहिरपि। प्रविधिमाध्यमेन वाट्सअप्, ट्विटर, फेसबुक, ब्लॉग, यूट्यूब बहुविध सन्ति उपकरणानि, साधनानि, येन शिक्षकः छात्रैः सह सर्वदा सर्वत्र संयुक्तः भवितुम् अर्हति। संस्कृतशिक्षणे अयं फ्लिप्ड अधिगमः कथं भवेत्? किञ्चित् वयं तत्र फ्लिप्ड अधिगमस्य विषये चर्चां कुर्मः। तो संस्कृतशिक्षणे अस्य उपागमस्य सर्वाधिकी उपयुक्तता वर्तते। सम्प्रति अधिकांशाः छात्राः संस्कृतमातृभाषिणः नैव सन्ति। अतः संस्कृतस्य सर्वे विषयाः आरम्भिकस्तरे अपेक्षाकृत दुष्कराः प्रतीयन्ते। यतोहि मातृभाषा संस्कृतं नास्ति, अतः यदि कश्चन आगत्य कक्षायां संस्कृतं वदति तर्हि काठिन्यं छात्राः अनुभवन्ति। आरम्भिकस्तरे यदा संस्कृतस्य अध्ययनस्य आरम्भं कुर्वन्ति तदा सूचना संप्रेषण प्रविधिं प्रयुज्य विषयेषु सारल्यं गभीर अधिगमं कारयितुं शक्यते। चलचित्र व्याख्यानैः, श्रव्यसाधनैः, संगणकमाध्यमेन च संस्कृतशिक्षणस्य विपर्ययं कर्तुं शक्यते। अर्थात् कक्षाकार्यस्य स्थाने गृहकार्यगतिविधयः और गृहकार्यस्थाने कक्षाकार्यमिति। वयं ब्लूम टेक्सोनॉमी, ब्लूम शैक्षिक उद्देशानां वर्गीकरणम् इत्यस्मिन् विषये जानीमः। तत्र प्रायः संज्ञानात्मक पक्षे ब्लूम महोदयेन षड्विध यद् रिवाइज्ड ब्लूम टेक्सोनॉमी वर्तते, संशोधित वर्गीकरणं यदस्ति तत्र षड्विध ज्ञानात्मक संज्ञानात्मक पक्षस्य षड् स्तराः सन्ति। तत्र प्रथमं वर्तते रिमेम्बर अथवा स्मरणं, तदनन्तरम् अवबोधः, तृतीयम् अनुप्रयोगः, चतुर्थं विश्लेषणं, पंचमं मूल्याङ्कनं, षष्ठं सर्जनं च। पारंपरिक कक्षाधिगमे किं भवति यत् छात्राः यः निम्नतम स्तरस्य उद्देश्यम् अस्ति, यथा स्मरणात्मकम् उद्देश्यम् अपि च अवबोधात्मकम् उद्देश्यं, तद् उद्देश्यस्य पूर्ति कक्षायां कुर्वन्ति। कक्षायां विषयस्य स्मरणं कुर्वन्ति, आदर्शवाचने, अनुवाचने, सस्वरवाचने, बारं बारं पठने, अपि च विषयम् अधिगच्छन्ति, अवगच्छन्ति, काठिन्यनिवारणे, पाठप्रवर्धने, एतत् सर्वं तस्य विषयस्य अवबोधाय। अवबोधप्रश्नाः भवन्ति, तेन माध्यमेन तस्य अवबोधः जातः न वा इति वयं पश्यामः। किन्तु फ्लिप्ड अधिगमे एवं नास्ति। फ्लिप्ड अधिगमे विषयस्य स्मरणस्य कार्यम् अपि च अवबोधस्य कार्यं छात्रः गृहे एव करोति। गृहे एव एतत् कार्यं सम्पाद्य छात्रः विद्यालयम् आगच्छेत्।
पारंपरिक प्रणाल्याम् उच्च स्तरस्य ये यानि उद्देश्यानि सन्ति, अनुप्रयोगात्मकम् उद्देश्यं, विश्लेषणात्मकम् उद्देश्यं, मूल्यांकनात्मकम् उद्देश्यं, सर्जनात्मकं च उद्देश्यम्। एतेषाम् उद्देश्यानां पूर्तये शिक्षकेण किमपि न क्रियते। छात्राः एकाकिनः एव उच्चस्तरस्य कार्याणि गृहकार्यरूपेण काठिन्यम् अनुभवन्तः यथा कथञ्चित् सम्पादयन्ति। किन्तु फ्लिप्ड अधिगमे शिक्षकः छात्राश्च परस्परं सहयोगेन उच्च अधिगम स्तरीयानि इमानि कार्याणि कक्षायां सम्पादयन्ति। वयं दृष्टवन्तः यत् कथं ब्लूम् शैक्षिक उद्देश्यानां वर्गीकरणाधारेण फ्लिप्ड अधिगमस्य सम्प्रत्ययः सरलतया अवगन्तुं शक्यते। इदानीं वयं चिन्तयामः यत् यदि संस्कृतकक्षायाम् अस्माभिः फ्लिप्ड अधिगमः इतोपि सम्यक्तया करणीयः तर्हि कथं कर्तुं शक्यते? सूचना संप्रेषण प्रविधेः साहाय्येन संस्कृतभाषाकौशलानां विकासः भवितुम् अर्हति। श्रवणं, भाषणं, पठनं, लेखनम् इति चत्वारि कौशलानि सन्ति। फ्लिप्ड अधिगमे सूचना संप्रेषण प्रविधिः भाषाकौशलानां विकासाय उपयोगी अस्ति। एकैकं कौशलं पश्यामः चेत् प्रथमं कौशलं भवति श्रवणं। संस्कृतभाषायाः अभ्यासाय, संस्कृतभाषायां दक्षता सम्पादनाय महत्वपूर्णं कौशलं भवति श्रवणकौशलं। प्रथमं कौशलमपि श्रवणकौशलमेव। यावत् कस्याश्चित् भाषायाः श्रवणं न क्रियते तावत् तस्यां भाषायाम् उच्चारणं, सम्भाषणमपि कर्तुं वयं न शक्नुमः। अतः प्रथमतया श्रवणकौशलं। तो श्रवणकौशलस्य अभ्यासे सूचना संप्रेषण प्रविधिः अस्मान् महत् उपकरोति। कथं वयं छात्रान् अपि श्रवणकौशलस्य विकासे साहाय्यं कर्तुं शक्नुमः? तत्र प्रथमः भवति अङ्कीयकथाः, डिजिटल स्टोरीज इति। तो संस्कृतमाध्यमेन वयम् अङ्कीयकथानाम् अभिलेखनं कृत्वा वयं छात्रेभ्यः दातुं शक्नुमः। छात्राः अङ्कीयकथानां श्रवणं कुर्वन्ति, यतोहि कथाश्रवणे रुचिः भवति। कथाश्रवणेन सरलतया अवबोधः अपि भवति। कथायाः श्रवणं यदा क्रियते तदा तत्र आगतेन आरोहेण अवरोहेण अपि विषयस्य सारल्यं भवति। अतः आरम्भिकस्तरे डिजिटल स्टोरीज, अङ्कीयकथाः वयं दातुं शक्नुमः छात्रेभ्यः। अपि च श्रवणकौशलस्य विकासाय श्रव्य अभिलेखनं, ऑडियो रिकॉर्डिंग्स इति, कथाम् अतिरिच्य अन्येषां गद्यांशानां पद्यांशानां वा रिकॉर्डिंग कृत्वा अभिलेखनं कृत्वा शिक्षकः छात्रेभ्यः दातुं शक्नोति। यस्य श्रवणं कृत्वा कस्यचित् श्लोकस्य, कस्यचित् गद्यांशस्य वा कथं शुद्धतया उच्चारणं करणीयम् इति छात्राः अवगन्तुं शक्नुवन्ति। और आवश्यकं नास्ति यत् कक्षायां शिक्षकः आदर्शवाचनं कुर्यात्। एतत् रिकॉर्डिंग कृत्वा यदि छात्रेभ्यः दीयते तर्हि छात्राः गृहे एव वारं वारं श्रुत्वा सम्यक्तया अभ्यासं कर्तुं शक्नुवन्ति। तृतीयं भवति क्रमाङ्कीय श्रव्यमाध्यमः, पॉडकास्ट इति। एतदपि एकं श्रव्यप्रारूपं वर्तते, यस्य स्थापनं प्रायः वयं जालपुटे कुर्मः। अनेन माध्यमेन अपि संस्कृतस्य विषयाः क्रमाङ्कीय श्रव्यमाध्यमेन अपि प्रस्तोतुं शक्नुमः। श्रव्यपुस्तकानि, सम्पूर्णानि पुस्तकानि अपि श्रव्यप्रारूपे भवितुम् अर्हन्ति। श्रवणकौशलानन्तरं द्वितीयं कौशलं वर्तते भाषणं कौशलं। श्रवणकौशलं ग्रहणात्मकं कौशलमासीत्, भाषणकौशलं अभिव्यक्त्यात्मकं कौशलं वर्तते। भाषणे अभिव्यक्तिः भवति। तो अत्रापि साहाय्यं भवितुम् अर्हति। भाषणकौशले दूरवाणी सहकृतभाषा अधिगमः। अत्र दूरवाण्यां बहुविध अनुप्रयोगाः सम्प्रति आगताः, येन माध्यमेन छात्रः संस्कृतस्य अध्ययनं कर्तुं शक्नोति। तत्र उच्चारणं कृत्वा स्थापयितुं शक्नोति, संवादं कर्तुं शक्नोति,
संवादार्थम् आवश्यक शब्दावलीनां चयनं कर्तुं शक्नोति। अतः तेन तस्य भाषणकौशलस्य विकासः भवति। अभिनयः, चलचित्राणां वा रचना, संवादाभिनयः, तस्य एकं लघुचलचित्रं भवितुम् अर्हति। संस्कृतछात्राणां यदि वयं वदामः छात्रान् यद् भवताम् एकं लघुचलचित्रं भविष्यति, तर्हि ते सम्यक्तया संस्कृतसंवादान् अभ्यस्य अस्माकं पुरतः आगच्छन्ति। यदि तेषाम् अभ्यासः सम्यक् भवति, तेषां भाषणकौशलस्य विकासः भवति। तत् चलचित्रमाध्यमेन अपि भाषणकौशलस्य विकासः भवितुम् अर्हति। दृश्यसम्मेलनं, वीडियो कान्फरेन्सिङ्ग्, तत्र परस्परं संवादः, चर्चायाः कृते अवसरः मिलति। अतः भाषणकौशलस्य विकासाय एते अंशाः प्रमुखाः सूचनासम्प्रेषणप्रविधेः। तृतीयं कौशलं वर्तते पठनं कौशलम्। अत्र जालाधारितं पठनं, वेब् बेस्ड् रीडिङ्ग् इति वयं छात्रान् वक्तुं शक्नुमः यत् अस्मिन् जालपुटे गच्छन्तु, तत्र एतत् पठित्वा आगच्छन्तु। तर्हि छात्राः तत् अन्विष्य तत्र एव पठनं कृत्वा कक्षाम् आगच्छन्ति। तर्हि स्मरणात्मकस्य अवबोधात्मकस्य च स्तरस्य उद्देश्यस्य पूर्ति तत्रैव भवितुम् अर्हति। पठनस्य अपि सम्यक् अभ्यासः भवितुम् अर्हति। यतोहि प्रायः पुस्तकपठने छात्राणां रुचिर्नास्ति। सम्प्रति यः छात्रः भवति तस्य अधिका रुचिः पुस्तकस्य स्थाने जङ्गमदूरवाण्या भवति अथवा सङ्गणके भवति। अतः वयम् अस्माकं विषयं तत्र नयामः। यदि छात्रः पुस्तकं प्रति न आगच्छति, तर्हि पुस्तकं छात्रां प्रति सूचनासम्प्रेषणप्रविधिमाध्यमेन गन्तुम् अर्हति। अतः जाल आधारितं पठनं, वेब बेस्ड रीडिंग इति। अपरञ्च संवहनीय अभिलेख प्रारूप पुस्तकम्, आङ्ग्लभाषायां कथयामः चेत् पोर्टेबल डॉक्यूमेंट फॉर्मेट PDF पुस्तकानि। शिक्षा भारं विना इति यशपालसमित्याः कथितम् आसीत् यत् छात्राणां भारः अत्यधिकः वर्तते। अतः भारं विना शिक्षा कथं भवेत्? संवहनीय अभिलेख प्रारूप पुस्तकं शिक्षा भारं विना इत्यस्मिन् दिशि महत्वपूर्णकार्यं निर्वहति, महत्वपूर्णां भूमिकां निर्वहति। अतः वयं संस्कृतस्य अधिकाधिक ग्रन्थानां PDF माध्यमेन निर्माणं कर्तुं शक्नुमः। छात्रेभ्यः PDF माध्यमेन प्रेषयितुं शक्नुमः। संस्कृतपाठ्यपुस्तकं भवेत्, संस्कृतसन्दर्भग्रन्थाः वा भवेयुः, सर्वे छात्राणां मोबाइल मध्ये, छात्राणां सङ्गणके वा भवेयुः चेत् तेषां पठनकौशलस्य विकासः इतोपि सम्यक्तया भवितुम् अर्हति। चतुर्थं कौशलं वर्तते लेखनकौशलं। यतोहि लेखनस्य अपि आवश्यकता वर्तते। लिपिः आधारेण लेखनं शक्यते। वेब प्रविधिः अत्र एका प्रमुखा प्रविधिः भवति। अस्य मुख्य अंशः भवति सहभागः। अतएव अस्य अपरं नाम वेब सहभागिता प्रविधि, वेब शेयरिंग मेथड इत्यपि अस्ति। अस्य प्रविधेः संक्षिप्ताभिधेयः स्लेट्स् अपि वर्तते। अत्र एकैकस्य अक्षरस्य अर्थं वयं पश्यामः। प्रथमम् अक्षरं भवति सर्च इति। एस् इत्यस्य तात्पर्यं सर्च, अन्वेषणं। छात्रः वेब मध्ये अन्वेषणं कुर्यात्। पुनश्च एल् इत्यस्य तात्पर्यं वर्तते लिङ्क्, तत्र योजकत्वेन लिङ्क् इति कार्याणि कुर्वन्ति। तृतीयम् अक्षरं ए, ऑथरशिप्, अधिकारिता भवति। छात्राणां यदि छात्राः वेब मध्ये अन्वेषणं कुर्वन्ति, तत्र योजयन्ति, तत्र यत् लिखन्ति तत्र अधिकारः अपि छात्राणां भवति। पुनश्च टेक्स्, बन्धाः, अन्यान् ये तत्र पठेयुः तान् छात्राः तत्र आनीय तेषां बन्धनं कर्तुं प्रभवन्ति, तान् टेक् कर्तुं शक्नोति। एक्स्टेन्शन्, पुनश्च विस्तारः। छात्राः यद् लिखितवन्तः तस्य विस्तारं कर्तुं शक्नुवन्ति, सर्वत्र प्रेषयितुं शक्नुवन्ति, सर्वान् दर्शयितुं शक्नुवन्ति। पुनश्च एस्, अन्तिमम् एस् भवति सिग्नलिङ्ग्, सङ्केतनमिति। तत्र सङ्केत अक्षराणि, कूटक्षराणि इत्येषामपि विषये प्रविधिमाध्यमेन सिग्नलिङ्ग् कर्तुं शक्यते। वेब् अनन्तरम् अग्रिमं भवति संस्कृतशब्दकोशः।
चतुर्णां कौशलानां विकासानन्तरं संस्कृतशब्दकोश इत्यस्मिन् क्षेत्रे अपि संस्कृत फ्लिप्ड अधिगमप्रणाली अस्मान् उपकरोति। कथमिति चेत् कस्यापि भाषायाः विकासः शब्दकोशं विना न भवितुमर्हति। यावत् शब्दानां ज्ञानं न भवति तावत् भाषाधिगमे महत् काठिन्यं भवति। अत एव भाषार्जने शब्दकोशस्य महती आवश्यकता। तत्रापि संस्कृतवाङ्मयम् एतावत् बृहत् वर्तते यस्मिन् शब्दानां सीमा नास्ति। तर्हि कथं शब्दकोशज्ञानं कारयेत्? संस्कृतशिक्षणे इत्यर्थं सूचना संप्रेषण प्रविधेः प्रयोगः सहकारं करोति। प्रथमं तत्र अंकीय शब्दकोश, डिजिटल वोकैब्युलरी, डिजिटल डिक्शनरीज। संस्कृत शिक्षणे अंकीय शब्दकोशाणां प्रयोगः करणीयः। एतदर्थं संस्कृत शिक्षकैः, प्रशिक्षकैः, शिक्षाविद्भिः च विभिन्न विषयाणाम् अंकीय शब्दकोशाः निर्मातव्याः। यथा सान्दर्भिक अंकीय शब्दकोशाः, भोजनालय संबंधित शब्दकोशः, आधुनिक विषयाणाम् अंकीय शब्दकोश इत्यादीनां निर्माणं प्रयोगश्च करणीयम्। अनेन छात्राः आवश्यकतानुगुणं शब्दानां झटिति प्रयोगं कर्तुं समर्थाः भविष्यन्ति। शब्दक्रीडाः, शब्दक्रीडापि फ्लिप्ड अधिगमे संस्कृतशिक्षणं भशम् उपकर्तुं शक्नोति। विभिन्न विषय आधारित शब्दक्रीडायाः निर्माणं कृत्वा कारयित्वा च संस्कृतशिक्षणे नूतन प्रविधेः प्रयोगं कर्तुं शक्यते। श्रव्यपुस्तकानि शब्दकोश अभिवर्धनाय एतेषां पुस्तकानां प्रयोगं कर्तुं शक्यते। श्रव्यपुस्तके यस्य शब्दस्य ज्ञानं देयम् अस्ति तस्मिन् शब्दे ध्वनिः वर्धयेत्। संस्कृतशिक्षणस्य विभिन्नपक्षेषु सूचना संप्रेषण प्रविधेः प्रयोगं कर्तुं शक्यते। करणीयञ्च गद्यशिक्षणे, पद्यशिक्षणे, व्याकरणशिक्षणे, कक्षाशिक्षणे, नाट्यशिक्षणे सर्वत्र सूचना संप्रेषण प्रविधेः प्रयोगः छात्राणां कृते स्वज्ञाननिर्माणे साहाय्यं विदधाति। फ्लिप्ड अधिगम प्रणाल्यां संस्कृतशिक्षणे सारल्येन अधोलिखित सूचना संप्रेषण प्रविधेः प्रयोगं कर्तुं शक्यते। यथा संगणकं, कंप्यूटर, वैपुस्तकम्, ई-बुक्स, अंतर्जालम, इंटरनेट, अंतःक्रियात्मक फलकम, इंटरेक्टिव बोर्ड्स, श्रव्य दृश्य साधनानि, ऑडियो विजुअल एड्स, दूरदर्शनम, टेलीविजन, प्रक्षेपकः, प्रोजेक्टर, ध्वनि संग्राहकः, टेप रिकॉर्डर, दूरवाणी, मोबाइल फोन इत्यादि बहूनि उपकरणानि अस्मान् उपकुर्वन्ति संस्कृतशिक्षणे सूचना संप्रेषण प्रविधेः प्रयोगाय। अन्ते वयं पश्यामः यत् यथा पुरा उपनिषद्काले गुरवः आश्रमे तत्काले उपलब्ध सर्वविध संसाधनैः गतिविधि माध्यमेन विषय अवबोधाय छात्राणां कृते विस्तृत परिप्रेक्ष्यं प्रयच्छन्ति स्म। अपि च उच्चस्तरीय विषयेषु गुरवः उपदेशादिकं कुर्वन्ति स्म। तथैव वयम् आधुनिक प्रविधिं प्रयुज्य फ्लिप्ड अधिगम प्रणाल्या संस्कृत शिक्षणं पुनः रुचिकरं कर्तुं शक्नुमः। आशा से यत् अनेन व्याख्यानेन भवन्तः संस्कृत शिक्षणे सूचना संप्रेषण प्रविधिः फ्लिप्ड अधिगमश्च इत्यस्य विषयस्य अवधारणां विज्ञाय अस्य प्रयोगार्थं संसिद्धाः संजाताः स्युः इति। धन्यवादः।